जय श्री कुल देवता। यदि जीवन में साहस की कमी, शत्रु बाधा, कार्यों में रुकावट या बार बार आने वाले संकटों से परेशानी हो तो मंगलवार के दिन श्रद्धापूर्वक श्री मंगल कवच का श्रवण करें। इस कवच के 11 पाठ से मंगल देव की कृपा प्राप्त होती है तथा साहस, आत्मबल, कार्य सिद्धि और संकटों से रक्षा की प्रार्थना की जाती है। तो आइए प्रारंभ करते हैं इस कवच पाठ को। श्री मंगल कवचम्। अस्य श्री अंगारक कवच स्तोत्र मंत्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, अंगारको देवता, भौम प्रीत्यर्थं जपे विनियोगः। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्तांबरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अंगारकः शिरो रक्षेन् मुखं वै धरणीसुतः स्रवौ रक्तांबरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च। हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च। मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। रक्ताम्बरो रक्तवपुः किरीटी चतुर्भुजो मेषगमो गदाभृत् धरासुतः शक्तिधरश्च शूली सदा मम स्याद्वरदः प्रशान्तः। अङ्गारकः शिरो रक्षेन् मुखं वै धरणीसुतः। स्रवौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः। नासां शक्तिधरः पातु मुखं मे रक्तलोचनः। भुजौ मे रक्तमाली च हस्तौ शक्तिधरस्तथा। वक्षः पातु वराङ्गश्च हृदयं पातु रोहितः। कटिं मे ग्रहराजश्च मुखं चैव धरासुतः। जानुजङ्घे कुजः पातु पादौ भक्तप्रियः सदा। सर्वाण्यन्यानि चाङ्गानि रक्षेन्मे मेषवाहनः। यैदं कवचं दिव्यं सर्वशत्रुनिवारणं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसम्पत्प्रदं शुभं भुक्तिमुक्तिप्रदं नृणां सर्वसौभाग्यवर्धनं रोगबन्धविमोक्षं च सत्यमेतन्न संशयः। श्रीमार्कण्डेयपुराणे मङ्गलकवचं भौमार्पणमस्तु।